भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत षष्ठ स्कंध पंचम अध्याय। श्री शुक उवाच। तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञानयुतं पुत्रा न जनयद्विभुः। अपृथक्धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजासर्गे प्रतीचिं प्रययुर्दिशम्। तत्र नारायणसरस्तीर्थं सिन्धुसमुद्रयोः सङ्गमो यत्र सुमहन् मुनिसिद्धनिषेवितं तदुपस्पर्शनादेव विनिर्धूतमलाशयाः धर्मे पारमहंसे च प्रोत्पन्नमतयोऽप्युत। ते पिरे तपयो एवोग्रं पित्रादेशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः। उवाच चाथ हर्यश्वाः कथं शक्ष्यद वै प्रजाः अदृष्टवान्तं भुवो यूयं बालिसावत्पालकाः। तथैकपुरुषं राष्ट्रं बिलं चादृष्टनिर्गमं बहुरूपां स्त्रियं चापि पुंमांसं पुंश्चलीपतिं नदीमुभयतो बाहं पञ्चाद्भुतं ग्रहं क्वचिद्धंसं चित्रकथं चौरपव्यं स्वयं भ्रमिं। कथं स्वपितुरादेशं विद्वांसो विपश्चितः अनुरूपमवेज्ञाय अहो सर्गं करिष्यथ। श्री शुक उवाच। तन्निशम्याथ हर्यश्वा औत्पत्तिकमनीषया वाचः कूटं तु देवर्षेः स्वयं विम्रसूर्धिया। भूः क्षेत्रं जीवसंज्ञं यदनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किं सत्कर्मभिर्भवेत्। एक एवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तं दृष्ट्वा भवं पुंसः किं सत्कर्मभिर्भवेत्। पुमान्नैवैति यद्गत्वा विलस्वर्गं गतो यथा प्रत्यगधामाविद इह किं सत्कर्मभिर्भवेत्। नानारूपात्मनो बुद्धिः स्वैरिणीव गुणान्विता तन्निष्ठां गतस्येह किं सत्कर्मभिर्भवेत्। तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्गतिर्बुधस्येह किं सत्कर्मभिर्भवेत्। सृष्ट्यप्यैकरीं मायां वेलाकुलान्तवेगितां मत्तस्य तां विज्ञस्य किं सत्कर्मभिर्भवेत्। पञ्चविंशतितत्त्वानां पुरुषोद्भूतदर्पणः अध्यात्मबुधस्येह किं सत्कर्मभिर्भवेत्। ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनं विविक्तपदमज्ञाय किं सत्कर्मभिर्भवेत्। कालचक्रं भ्रमिस्तीक्ष्णं सर्वं निष्कर्षयज्जगत् स्वतन्त्रं बुधस्येह
किं सत्कर्मभिर्भवेत्। शास्त्रस्य पितुरादेशं यो न वेद निवर्तकं कथं तद् अनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकचेतसः प्रययुस्तं परिक्रम्य पन्थानं निवर्तनम्। स्वरब्रह्मणि निर्भात ऋषिकेशपदाम्बुजे अखण्डं चित्तमावेश्य लोकाननुचरन्मुनिः नाशं निशम्य पुत्राणां नारदाखिलशालिनाम् अनवतप्यत्कः शोचन् सुप्रजस्त्वं शुचां पदम्। सभूयः पाञ्चजन्यायां येन परिशान्वितः पुत्रान् जनयद्दक्षः सबलाश्वान् सहस्रिणः ते च पित्रा समादेष्टाः प्रजासर्गे धृतव्रताः नारायणशरो जग्मुः यत्र सिद्धाः स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्म परमं ते पुस्तत्र महत्तपः। अबभक्षः कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन् मन्त्रमिमम् अभ्यस्यन्त इडस्पतिम्। ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्णाय महाहंसाय धीमहि। इति तानपि राजेन्द्र प्रजासर्गधियो मुनिः उपेत्य नारदः प्राह वाचः कूटानि पूर्ववत् दाक्षायणाः संशृणुत गदतो निगमं मम अन्विच्छतानुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्राता योऽनुतिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषो मरुद्भिः सह मोदते। एतावदुक्त्वा प्रययौ नारदो मोघदर्शनः तेऽपि चान्वगमन्मार्गं भ्रातॄणामेव मारिष। सदृचीनं प्रतीचीनं परस्यानुपथं गताः नाद्यापि ते निवर्तन्ते पश्चिमायामिनीरिव। एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतं पुत्रनाशमुपाशृणोत्। क्रोधनारदायासौ पुत्रशोकविमूर्छितः देवर्षिमुपलभ्याः रोषाद् विस्फुरिताधरः। श्रीदक्ष उवाच अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाध्वकार्यैर्भरकाणां भिक्षोर्मार्गः प्रदर्शितः। ऋणस्त्रिभिर्मुक्तानां मीमांसितकर्मणां विघातः श्रेयसः पापलोकयोरुभयोः कृतः। एवं त्वं निरनुक्रोशो बालानां मतिभिद्धरेः पार्षदमध्ये चरसि यशोहानिर्पत्रपः। ननु भागवता नित्यं भूतानुग्रहकातराः ऋते त्वां सौहृदघ्नं वै वैरङ्करं वैरिणां नेत्थं पुंसां विरागः स्यात् त्वया केवलिनां रसा मन्यसे यद्युपशमं स्नेहपाशनिकृन्तनं नानुभूय न जानाति पुमान् विशतीक्ष्णतां निर्विद्यते स्वयं तस्मान्
न तथा भिन्नदेहि परैः यन्नस्त्वं कर्मसन्धानां साधूनां ग्रहमेधिनां कृतवानसि दुर्मर्शं विप्रियं तवमर्षितं तन्तुकृन्तं यनस्त्वं भद्रं चरः पुनः तस्माल्लोकेषु ते मूढ न भवेद् भ्रमतः पदं। श्री शुकोवाच प्रतिजग्राह तद्बाढं नारदः साधुसम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वरः स्वयम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठे स्कन्धे नारदशापो नाम पंचमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।